रामो राजमनिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः. We'll revise the previous shlokas. प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव ध्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम्. सुदीक्षा भगिनी. सुदीक्षा भगिनी. आं भगिनि। ओमित्येकाक्षरं ब्रह्म ओमित्येकाक्षरं ब्रह्म। ओमित्येकाक्षरं ब्रह्म। व्याहरन् मामनुस्मरन् व्याहरन् मामनुस्मरन्। व्याहरन् मां मनुस्मरन्। व्याहरन् व्याहरन् मामनुस्मरन् व्याहरन् मां मनुस्मरन्। व्याहरन् मामनुस्मरन्। यः प्रयाति त्यजन् देहम् यः प्रयाति त्यजन् देहं। यः प्रयाति त्यजा देहम्। यः प्रयाति त्यजन् देहम् यः प्रयाति त्यजन् देहम्। यः प्रयाति त्यजन् देहम्। It is not yaf prayati tyajan deham. It is yaf prayati tyajan deham. यः प्रयाति त्यजन् देहम्। Prayati paramam gatim. स याति परमां गतिम्। स याति परमां गतिम्। This T is short. So sayati paramam gatim. स याति परमां गतिम्। One more time.
स याति परमागतिं परमां गतिं परमां गतिम् उत्तमं राजलक्ष्मी भगिनी Please, release me ओमित्येकाक्षरं properly. ब्रह्म Did you call Devika? ओमित्येकाक्षरं ब्रह्म ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् प्रयाति त्यजन् देहम् यः प्रयाति जयन् देहं यः प्रयाति द्ययन् देहं त्यजन् देहम् द्यजन् देहं one more time भगिनी இன்னொரு தடவை சொல்லட்டுமா भगिनी यः प्रयाति द्यजन् देहं स याति परमां गतिम् स याति परमां गतिं स याति परमां गतिं स याति परमां गतिं स याति परमां गतिं द இல்ல த स याति परमां गतिम् स याति परमां गतिं उत्तमं भगिनी श्लोका धन्यवादः यः प्रयाति आं श्लोका ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् यः प्रयाति त्यजन् देहं स याति परमां गतिम् यः प्रयाति त्यजन् देहं स याति परमां गतिम् उत्तमं रूपा भगिनी ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् Can you say the first line again? ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् उत्तमं भगिनी उत्तमं भक्ति धन्यवादः धन्यवादः भक्ति फुल श्लोक आम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् उत्तमं साई कुलकर्णी भगिनी अनन्यचेताः सततम् अनन्यचेताः सततम् अनन्यचेताः सततम् यो मां स्मरति नित्यशः यो मां स्मरति नित्यशः यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ तस्याहं सुलभः पार्थ तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः
नित्ययुक्तस्य योगिनः नित्ययुक्तस्य योगिनः उत्तमं भगिनी। उमा पाटिल भगिनी। आम् धन्यवादः हरि अनन्यचेता सततम् अनन् अनन्यचेता सततम् अनन्यचेतः सततम् एकनिमिषं भगिनी। हा 1 मिनिट भगिनी, 1 मिनिट। ओके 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 यो मां स्मरति नित्यशः यो मां स्मरति नित्यशः यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ तस्याहं सुलभः पार्थ तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः नित्ययुक्तस्य योगिनः नित्ययुक्तस्य योगिनः उत्तमं भगिनी। बीना राघवन् भगिनी। अनन्यचेताः सततं धन्यवादः यो मां स्मरति नित्यशः। धन्यवादः। नमः। अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः भगिनी नित्ययुक्तस्य नित्ययुक्तस्य योगिनः। उत्तमं भगिनी। तेजल भगिनी। थैंक यू धन्यवाद। अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। उत्तमं भगिनी। रमाकण्डी भगिनी। अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। उत्तमं भगिनी। सुवर्णाकमत् भगिनी। मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः संसिद्धिं परमां गताः। उत्तमं भगिनी। नेत्रा भगिनी। धन्यवादः। मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम्
दुःखालयमशाश्वतम् दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः संसिद्धिं परमां गताः संसिद्धिं परमां गताः। उत्तमं भगिनी। राधा भगिनी मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम्। Bhagini, that kha has to be stressed. Dukkhalaya. दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। उत्तमं भगिनी। मालती बालाजी भगिनी धन्यवादः। आमुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। उत्तमं भगिनी। देविका भगिनी Yes, ma'am. मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। उत्तमं भगिनी। ज्ञानदा Thank you. धन्यवादः। आब्रह्म भुवनाल्लोकाः आब्रह्म भुवनालोकाः आब्रह्म भुवनालोकाः भुवनाल्लोकाः भुवनालोकाः It is not भुवनालोकाः, it is भुवनाल्लोकाः भुवनाल्लोकाः। पुनरावर्तिनोऽर्जुन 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 मामुपेत्य तु कौन्तेय मामुपेत्य तु कौन्तेय मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते। आम् उत्तमं। जङ्कना भगिनी धन्यवादः। ब्रह्म भुवनाल्लोकाः धन्यवादः। जङ्कना भगिनी मोक्षदा भगिनी ब्रह्म भुवनाल्लोकाः ब्रह्म भुवनाल्लोकाः ब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन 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 मुपेत्य तु कौन्तेय
मामुपेत्य तु कौन्तेय मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते पुनर्जन्म न विद्यते। उत्तमं भगिनी। प्रमोद धन्यवादः। महोदय। धन्यवादः। प्रमोद महोदय। आम्। आब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। धन्यवाद। उत्तमं महोदय। ए विजयश्री भगिनी। ब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते ब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। उत्तमं भगिनी। उमा रामाराव भगिनी। ब्रह्म भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। भगिनी के से धन्यवादः। ब्रह्म भुवनाल्लोकाः आगे ब्रह्म भुवनाल्लोकाः। उत्तमं भगिनी। धन्यवादः। धन्यवादः। सीमा भगिनी। सहस्रयुगपर्यन्तं सीमा भगिनी। छाया भगिनी। आम्। सहस्रयुगपर्यन्तं सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः अहर्यद्ब्रह्मणो विदुः अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् रात्रिं युगसहस्रान्ताम् रात्रिं युगसहस्रान्ताम् ते होरात्रविदो जनाः ते होरात्रविदो जनाः ते होरात्रविदो जनाः। उत्तमं भगिनी। चिन्मयी। धन्यवादः। धन्यवादः। चिन्मयी। रामाराव महोदय। Yes, ma'am. सहस्रयुगपर्यन्तं सहस्रयुगपर्यन्तम् सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः ब्रह्मणो विदुः अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् रात्रिं युगसहस्रान्ताम् रात्रिं युगसहस्रान्ताम् ते होरात्रविदो जनाः
तेहोरात्रविदो जनाः तेहोरात्रविदो जनाः। उत्तमं महोदय। मोहना भगिनी। धन्यवादः। धन्यवादः। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहोरात्रविदो जनाः। रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः। भगिनी युगसहस्रान्तां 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 ता इल्ल ता सहस्रान्तां युगसहस्रान्तां। उत्तमं भगिनी। थैंक यू। धन्यवादः। कविता भगिनी। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहोरात्रविदो जनाः। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहेरात्रविदो जनाः। देहोरात्रविदो जनाः। Can you say that again, Bhagini? देहोरात्रविदो जनाः। तेहोरात्र देहोरात्रविदो जनाः। उत्तमं भगिनी। राजश्री भगिनी। धन्यवादः। धन्यवादः। Can I recite now? भगिनी। Hello? सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोरात्रविदो जनाः। उत्तमं भगिनी। अस्तु समापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। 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 धन्यवादः।